ग्रन्थाः बादरायण प्रभृतिभिः प्रणीताः। भगवत्पादाः नन्विमे शिथिलायन्ते। सत्यं न कोऽप्येषां परिरक्षणे कृतपरिकरः मया तु यथाशक्ति प्रयत्यते तथापि शिथिलायन्ते। स च वैदिको धर्मः सा चोपनिषत्परा। इदानीं तत्सर्वं शिथिलायते। अपिमानी विभाज्य विशोध्य संस्क्रियाम्। महान् सन्तोषः। मन्ये महर्षीणां मनीषैव तादृशी यदेतेषाम् उद्धारो भवता भवेत्। समधीष्व प्रणयग्रन्थान् बोधय जनं पृच्छयदनधिगतम् प्रयते समाधातुम्। अहो अनेन शङ्करयतिना वेदवादानां नवं रूपमाहितम्। अहो परिणदं पाण्डित्यं बाढम् अपूर्वं भाष्यं। परन्तु छान्दोग्ये सर्वं ब्रह्मेत्याह। कथमिदं श्रद्धेयं ब्रूहि। कथमिदं श्रद्धेयं? कथमिदं श्रद्धेयम्? कथमिदं विश्वसितुं शक्यं? सदानन्द, विद्यानन्द, चिदानन्द, आज्ञरस, अनन्तगिरि आगम्यत। सर्वैरागम्यत। तच्च सकाशे गच्छत। कथमिदं विश्वसितुं शक्यं? कथमिदं विश्वसितुं शक्यं? सर्वं ब्रह्मेत्याह। सर्वं ब्रह्मेत्याह। कथमिदं विश्वसितुं शक्यं? कथमिदं विश्वसितुं शक्यं? सर्वं ब्रह्मेत्याह। सर्वं ब्रह्मेत्याह। कथमिदं विश्वसितुं शक्यं? कथमिदं विश्वसितुं शक्यं? सर्वं ब्रह्मेत्याह। सर्वं ब्रह्मेत्याह। कथमिदं विश्वसितुं शक्यं? कथमिदं विश्वसितुं शक्यं? मृत्तिकेत्येव सत्यम्।
आगम्यताम् आगम्यताम् नायं मम प्रज्ञावादः वेददर्शिनां महर्षिणां दर्शनम् सत्यकामोहजाबालो जबलां मातरमामन्त्रयां चक्रे ब्रह्मचर्यं भवति विवत्स्यामि किं गोत्रोद्भगमस्मि इति। अम्बा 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 वत्स सत्यकाम किं गोत्रोऽहमस्मि अम्बा किं गोत्रोऽहमस्मि ब्रह्मचर्यं भवति विवत्स्यामि किं गोत्रोऽहमस्मि ब्रह्मचर्यं भवति विवत्स्यामि किं गोत्रोऽहमस्मि अम्बा बह्वहं चरन्ति परिचारिणि ये गोत्रस्त्वमसि जावानात् नामाहमस्मि सत्यकामो नाम त्वमसि। नाहमेतद्वेद वो यत्गोत्रोऽहमस्मि अपृच्छं मातरं सा मां प्रत्यब्रवीत् नाहमेतद्वेद तातेति जबाला नमसा सत्यकामो नामोऽहम् सोऽहं सत्यकामो जाबालोऽस्मि भो। नैतदब्राह्मणो विवक्तुमर्हति समिदं सौम्याहर उपत्वा नेष्ये नैतादृशं ब्राह्मणस्यास्ति वित्तम् यदेकता समता सत्यता च ईदृशी किला सत्यनिष्ठा पुरातनानां जीवनादर्शः अक्षराणि उच्यन्ते न क्षरन्तीति अक्षराणि ज्ञातं वा व्याकरणं विना शाब्दबोधः न जायते किमरे अत्र तूष्णीम् उपविशसि दृष्टं वा यदा अयं कमण्डलुः अदोदः पतति तदा डुङ् इति शब्दो भवति अवधत्त तेनैव एको धातुर्भवति दुपुरिण्यकरणे इति सूर्ये ज्योतिषि जुहोमि स्वाहा अये विष्णु स्वाहा अये शंकर आज